श्रीत्रिविक्रम स्तोत्रम्। विदारितारि संघातं पदाक्रान्तजगत्त्रयं गदाचक्रधरं धीरं सदा वन्दे त्रिविक्रमं। शङ्खाम्भोजकरत्वन्वहुङ्कारार्दितदानव शङ्कातङ्कहराहं ते किङ्करोऽस्मि त्रिविक्रमम्। सच्चक्रं कृपाविपुललोचनम् अपारसुगुणस्तोमम् उपासेतं त्रिविक्रमं। रमाधराश्लिष्टपार्श्वं समस्तसुरसेवितं भ्रमादिदोषहरं तं नमामि त्रिविक्रमम्। गङ्गामङ्गुष्ठतोऽसृजत् तुङ्गामरचया तुङ्गं तङ्गयामि त्रिविक्रमं। नानालङ्कारभरितं पिनावयावमोहनं ध्यानानन्दमयं वन्दे श्रीनाथं तं त्रिविक्रमम्। वन्द्याङ्घ्रिं नन्दीतीर्थमुनेः प्रियं कन्दर्पकोटिलावण्यं तं ध्यायामि त्रिविक्रमं। सुधाकुन्देन्दुधवलमधकृतचराचरम् उदारमादरत्वन्वे त्रिधामानं त्रिविक्रमम्। बोधप्रदमहर्निशम् आधारं नौमि जगतां श्रीधामानं त्रिविक्रमम्। अनुयागेन बलिनामनुनामनेन च दिने दिनेर्चितं वन्दे मनसा तं त्रिविक्रमम्। नैवेद्यैर्भक्ष्यैश्च विविधैः सदा नृत्यवादित्रगीतैश्च तर्पयामि त्रिविक्रमं। वादिराजेन्द्रवरदं सोदापुरनिवासिनं मोदप्रदं सदा वन्दे माधवं त्रिविक्रमम्। दीपैरपि मनप्रिये तापसैः पूजितं वन्दे श्रीपतिं तं त्रिविक्रमं। योऽसौ धवलगङ्गाया पार्श्वे तिष्ठति सर्वदा देशे देशे च विख्यातमासेवेतं त्रिविक्रमम्। अग्रे निधाय श्रीदेवी पृष्ठे पार्श्वे च सज्जनान् स्वर्गिभिः परितः सेव्या मध्ये भाति त्रिविक्रम। शिलामये रम्यतमशालावलभिमण्डपैः कलशैश्चोल्लसद्देवालये भाति त्रिविक्रमम्। सूर्यश्च यावत् तिष्ठति मेदिनी तावत् त्रिविक्रम सोऽयं पूज्यस्तिष्ठतु सज्जना। इदं स्तोत्रं वादिराजो मुदे सज्जन सन्तते
यधत्त तेन प्रीतोऽस्तु सदा श्रीदस्त्रिः